श्री गणपति अथर्वशीर्षां हरि ओं। नमस्ते गणपतये त्वमेव प्रत्यक्षां तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपं बिन्दरुत्तररूपं नादः सन्धानं संहिता संधिः सहसा गणेशविद्या गणकऋषिः निच्छृगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणां मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं दसृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षां योधीते सा ब्रह्मभूयाय कल्पते सा सर्वतः सुखमेधते सा सर्वविघ्नैर्न बाध्यते सा पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो अपिघ्नो भवति
धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयम्। यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं कामधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्था मनस्नन् जपति स विद्यावान् भवति। स यशोवान् भवति। इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति। यो दूरवान् कुरेर्यजति स वैश्रवणोपमो भवति। यो लाजेर्यजति स यशोवान् भवति। स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते। स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते। महादोषात् प्रमुच्यते। महापापात् प्रमुच्यते। स सर्वविद् भवति। स सर्वविद् भवति। यैवं वेद इत्युपनिषद्। ॐ भद्रं कर्णेभिः शृणुयाम देवा। भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्ट्वा वशेम देवहितं जदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः। स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। श्रीगणेशावतारे स्तोत्रम्। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः। न शक्यते कथं वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारस्य देहिनां ब्रह्मधारकः। मत्सरासुरहन्ताश सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ताश आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननश विज्ञेय सांख्येभ्यः सिद्धिदायकः। लोभात्सुरप्रहर्ता च मूषकः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हण। आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारस्य शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावताराश्च भीमानासुरनायकः। आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ये मया प्रोक्ता गणेशां सा विनायका। येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः। स्वानन्दवासकारेश गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्चाष्टौ विघ्नहरणा स्मृता। स्वानन्दभजनेनैव
लीलास्तत्र भवन्ति मया तत्र स्वयं लीन भविष्यति सुपुत्रक संयोगे मौनभावस्य समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानु ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदस्य स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगतां दृष्टा सर्वब्रह्मसुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सतेऽखिलं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं धनधान्यसमृद्ध्यादि प्रदं भावेन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणपतिस्तोत्रम् नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थे लभते विद्यां धनार्थे लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिं जपेद गणपति स्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षां तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरातात सर्वतो मां पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः
त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपं बिन्दरुत्तररूपं नादः सन्धानं संहिता संधिः सहसा गणेशविद्या गणकऋषिः निच्छृगायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणां मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं दसृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदथर्वशीर्षां योधीते सा ब्रह्मभूयाय कल्पते सा सर्वतः सुखमेधते सा सर्वविघ्नैर्न बाध्यते सा पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहाद्दास्यति स्वपापीयान् भवति सहस्रावर्तनात् यं यं कामधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति सवाग्मी भवति चतुर्था मनस्नन् जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूरवान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद भवति सा सर्वविद भवति यैवं वेद इत्युपनिषद ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वा सस्तनूभिः
वशीम देवहितं जदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। श्रीगणेशावतारे स्तोत्रम्। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारस्य देहिनां ब्रह्मधारकः मत्सरासुरहन्ताश सिंहवाहनगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ताश आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननश विज्ञेय सांख्येभ्यः सिद्धिदायकः लोभात्सुरप्रहर्ता च मूषकः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते। विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः। विघ्नराजावतारस्य शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावताराश्च भीमानासुरनायकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ये मया प्रोक्ता गणेशां सा विनायका येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारेश गणेशानः प्रकथ्यते। स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्चाष्टौ विघ्नहरणा स्मृता स्वानन्दभजनेनैव लीलास्तत्र भवन्ति। मया तत्र स्वयं लीना भविष्यति सुपुत्रक। संयोगे मौनभावस्य समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा। योगात्मकगणेशानु ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैकृता। नानाशान्तिप्रभेदस्य स्थाने स्थाने प्रकथ्यते। शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगतां दृष्टा सर्वब्रह्मसुपुत्रक। न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं वत्सतेऽखिलं। भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भावेन संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणपतिस्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं। भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च
एकदन्तं द्वितीयकं तृतीयं कृष्णपृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षां तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरातात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुष्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता संधिः सहसा गणेश विद्या गणकऋषिः निच्ऋगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणां मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं दसृष्ट्यादौ
प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षां योद्धीते सा ब्रह्मभूयाय कल्पते सा सर्वतः सुखमेधते सा सर्वविघ्नैर्न बाध्यते सा पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्था मनस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यम्। ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूरवान् कुरेर्यजति स वैश्रवणोपमो भवति यो लाजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रही महानद्यां प्रतिमा सन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद भवति सा सर्वविद भवति यैवं वेद इत्युपनिषद। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वासस्तनूभिः वशेम देवहितं जदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। श्रीगणेशावतारे स्तोत्रम्। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारस्य देहिनां ब्रह्मधारकः मत्सरासुरहन्ताश सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ताश आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजानन सविज्ञेय सांख्येभ्यः सिद्धिदायकः लोभात्सुरप्रहर्ता च मूषकः प्रकीर्तितः लंबोदरावतारो वै क्रोधसुरनिबर्हण आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः
कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारस्य शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च भीमानासुरनायकः आँखवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ये मया प्रोक्ता गणेशां सा विनायका येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारेश गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्चाष्टौ विघ्नहरणा स्मृता स्वानन्दभजने नैव लीलास्तत्र भवन्ति मया तत्र स्वयं लीना भविष्यति सुपुत्रक संयोगे मौनभावस्य समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानु ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैकृता नानाशान्तिप्रभेदस्य स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता योगस्य योगतां दृष्टा सर्वब्रह्मसुपुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितं वत्सतेऽखिलं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भावेन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशयः। श्रीगणपतिस्तोत्रम् नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थे लभते विद्यां धनार्थे लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिं जपेद गणपति स्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षान्तत्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात्
अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता संधिः सहसा गणेशविद्या गणकऋषिः निच्छृगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणां मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं दसृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षं योधीते सा ब्रह्मभूयाय कल्पते सा सर्वतः सुखमेधते सा सर्वविघ्नैर्न बाध्यते सा पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्था मनस्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूरवान् कुरेर्यजति स वै श्रवणोपमो भवति यो लाजेर्यजति
स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रही महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति यैवं वेद इत्युपनिषद्। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वांस्तनूभिः वशेम देवहितं जदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। श्रीगणेशावतारे स्तोत्रम्। आङ्गिरस उवाच अनन्ता अवताराश्च गणेशस्य महात्मनः न शक्यते कथं वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवताराश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान् वक्रतुण्डावतारस्य देहिनां ब्रह्मधारकः मत्सरासुरहन्ताश सिंहवाहनगः स्मृतः एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ताश आखुवाहनगः स्मृतः महोदर इति ख्यातो ज्ञानब्रह्मप्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः गजानन स विज्ञेय सांख्येभ्यः सिद्धिदायकः लोभात्सुरप्रहर्ता च मूषकः प्रकीर्तितः लंबोदरावतारो वै क्रोधसुरनिबर्हण आखुगः शक्तिब्रह्मासन् तस्य धारक उच्यते विकटो नाम विख्यातः कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधरः स्मृतः विघ्नराजावतारस्य शेषवाहन उच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः धूम्रवर्णावताराश्च भीमानासुरनायकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते एतेष्टौ ये मया प्रोक्ता गणेशां सा विनायका येषां भजनमात्रेण स्वस्वब्रह्मप्रधारकाः स्वानन्दवासकारेश गणेशानः प्रकथ्यते स्वानन्दे योगिभिर्दृष्टो ब्रह्मणि नात्र संशयः तस्यावताररूपाश्चाष्टौ विघ्नहरणा स्मृता स्वानन्दभजनेनैव लीलास्तत्र भवन्ति मया तत्र स्वयं लीन भविष्यति सुपुत्रक संयोगे मौनभावस्य समाधिः प्राप्यते जनैः अयोगे गणराजस्य भजनेनैव सिद्ध्यति मायाभेदमयं ब्रह्म निवृत्तिः प्राप्यते परा योगात्मकगणेशानु ब्रह्मणस्पतिवाचकः तत्र शान्तिः समाख्याता योगरूपा जनैः कृता नानाशान्तिप्रभेदस्य स्थाने स्थाने प्रकथ्यते शान्तीनां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता
योगस्य योगतां दृष्टा सर्वब्रह्मसु पुत्रक न योगात् परमं ब्रह्म ब्रह्मभूतेन लभ्यते एतदेव परं गुह्यं कथितां वत्सतेऽखिलं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं पुत्रपौत्रादिप्रदं स्तोत्रम् इदं शोकविनाशनं धनधान्य समृद्ध्यादि प्रदं भावेन संशयः धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्ति दृढकरं चैव भविष्यति न संशयः। श्री गणपति स्तोत्र। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपृङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थे लभते विद्यां धनार्थे लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिं जपेद गणपति स्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः।